चं यो रावणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्मद्विपते शं चतुष्पते ॐ शान्तिः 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 सहस्रशीर्षा पुरुषः सहस्राक्षसहस्रपाद् स भूमिं विश्वतो वृत्वा अत्यतिष्ठदशाङ्गुलं पुरुष एवेतकं सर्वं यद्भूतं यच्च भव्यं उदामृतत्वस्येषानः यदन्नेनाधिरोहति एतावानस्य महिमा अतो जायागश्च पूरुषः पादोऽस्य विश्वाभूतानि प्रभातस्यामृतं दिवि प्रभातोर्दौदैपुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं विक्रामतु शासनानशते कवि तस्मात् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यता पश्चाद्भूमिमधोत्पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वता वसन्तो अस्यासीदाज्यं ग्रीष्मयुग्मः शरद्दविः सप्तास्यासन् परिदयः त्रिसप्तसमितकृताः देवा यज्ञं धन्वानाः अपत्नं पुरुषं वशं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा यजन्ता साध्या ऋषयश्च ये तस्मात् यज्ञाः सर्वभूतः सम्प्रतं वृषदाज्यं पशूकस्ताकश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञाः सर्वभूतः रजस्सामानि जज्ञिरे चन्दाकुंसि जज्ञिरे तस्मात् यजुक्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयाददः गावोह जज्ञिरे तस्मात् जाता अजावयः यत्पुरुषं ददुः तदिदापि कल्पयन् मुखं किमस्य कौ बाहु कावूरु वादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु ततस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसी अन्तरिक्षं श्रीष्णौ द्यौ समवर्धदात् पद्भ्यां भूमिर्दिशश्रोत्राद् तथा लोकागुम् अकल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वा विपतन्यतास्ते दादा पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रथितः सदस्रः त्वमेवं विद्वान् अमृतः भवति नान्यपन्था यजनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् एकनाकं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यः सम्भूतपृथिवेदसा च विश्वकर्मणः समवर्धदाति तस्य त्वष्टा विदधद्रूपमेधि तत्पुरुषस्य विश्वामाजानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्परस्तात् त्वमेवं विद्वान् अमृत इह भवति नान्यपन्था विद्यते अयनाय प्रजापतिश्चरति गर्भे अन्ता अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां वदमिच्छन्ति वेदसः यो देवेभ्यो आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमोरुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्तैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ऋश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनुषाणाम् अमं मनुषाणां सर्वं मनुषाणाम्